परतत्त्वे सदा लीनो रामकृष्ण समाज्ञया यो धर्मस्थापनरतो वीरेशं तं नमाम्यहम् वीरेशं तं नमाम्यहम्। अधिगतभिदा पूर्वाचार्यानुपेत्य सहस्रथा सरिदिवि महीभेदान् सम्प्राप्य शौरिपदोत्कृता जयति भगवत्पाद श्रीमन्मुखाम्बुज निर्गता जननहरणी सूक्तिर्ब्रह्माद्वयैक परायण। भवतु एतावत्पर्यन्तं किमुक्तं ब्रह्मसाक्षात्कारं प्रति श्रवण मनन निदिध्यासादिकं कारणं नाम मनन निदिध्यासन सहकृतं श्रवणं ब्रह्मसाक्षात्कारे कारणम् इत्युक्तम्। पक्षान्तरे तु निर्गुणोपासनमेव ब्रह्मसाक्षात्कारे कारणम् इत्युक्तम्। एवञ्च कारणद्वयम् आगतम्। कारणद्वयम् आगतं चेत् उभयसाधारणं किञ्चित् करणं वक्तव्यं खलु। नाम ब्रह्मसाक्षात्कारे करणं किम् उभय न पक्षद्वय साधारणम् एकं किञ्चित् वक्तव्यं तत् किमस्ति इति प्रश्नः। तदेव ननु अस्मिन् पक्षद्वयेपि ब्रह्मसाक्षात्कारे किं करणम् इति चेत् केचिदाहुः प्रत्ययाभ्यासरूपं प्रसङ्ख्यानमेव प्रसङ्ख्यानं करणम् इति वदन्ति। प्रसङ्ख्यानं नाम प्रकृष्टेन ज्ञानधारा इति वक्तुं शक्यते। नाम प्रत्ययाभ्यासरूपा प्रत्ययाभ्यासरूपं यद्वर्तते अत्र निदिध्यासनं तत्र तु उपासनं खलु। उपासनायां प्रत्ययाभ्यासः वर्तते एव, निदिध्यासनमपि तादृशमेव वर्तते। एवञ्च उभयसाधारण्येन तदेव वक्तुं शक्यते। किञ्च साक्षात्कारस्य अव्यवहितपूर्ववृत्ति तदेव भवति पक्षद्वयेपि। इदानीं श्रवणमननानन्तरं निदिध्यासने क्रियमाणे किं निदिध्यासने क्रियमाणे ब्रह्मसाक्षात्कारो भवति खलु। एवञ्च ब्रह्मसाक्षात्कारस्य अव्यवहितपूर्वस्थाने किमस्ति निदिध्यासनं वर्तते। उपासनास्थले तदेव वर्तते, एकमेव उपासना मात्रमस्ति निर्गुणध्यानम्। अतः तस्यैव प्रसङ्ख्यानस्यैव करणत्वमस्तु तदेव वदन्ति। योगमार्गे आदितः आरभ्य उपासनारूपस्य साङ्ख्यमार्गे मननानन्तर निदिध्यासनरूपस्य तस्य सत्त्वात् अवगतं खलु। पक्षद्वयेपि तद्वर्तते न च तस्य। आचार्य, पृच्छतु कश्चित् प्रश्नः अस्ति। पृच्छतु। तत्र भवद्भिः यः उक्तं तत्र साधनस्य आवृत्तिः कर्तव्या आवृत्तिरसकृत्पदेशः इति भाष्ये अस्ति। हम्म, तत्र आवृत्तिः निदिध्यासनस्य वा उत श्रवणमनननिधित्रयाणामपि वा? त्रयाणाम् आवृत्तिः। निदिध्यासनस्य यद्यपि आवृत्तिरूपत्वमेव, निदिध्यासनं नाम आवृत्तिगुणकमेव वर्तते, तत्र चिन्ता नास्ति। श्रवणं मननमपि आवृत्त्यैव कर्तव्यम् इति। नाम अत्र पक्षद्वयमस्ति। किमस्ति इत्युक्तौ प्रथमतः आवृत्त्या श्रवणं कृत्वा नाम गुरुमुखात् पुनः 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 पौनःपुन्येन विचारं ब्रह्मविचारं कृत्वा तदनन्तरं मनने प्रवेशः। नैरन्तर्येण मननं युक्तिभिः तस्य दृढीकरणं कर्तव्यं। तदनन्तरम् अन्ते निदिध्यासने प्रवेशः इति वदन्ति केचन, किन्तु आनुभविकाः तथा न वदन्ति। नाम ये इदानीं साधनं कुर्वन्तः ये दृश्यन्ते तैः एवं श्रुतं। नाम मम गुरवः उक्तवन्तः, तेषां पितामहः
तेषां पितामहः एवमेव अन्तकाले सन्यासं स्वीकृत्य वेदान्तविचारादिकं कृतवान्। इदानीं ते स्वामिनः एवम् उक्तवन्तः, नाम त्रयमपि मिलित्वा पौनःपुन्येन अभ्यासः कर्तव्यः। नाम इदानीम् अद्य श्रवणं क्रियते खलु, आदिनं श्रवणं न क्रियते। एवञ्च गुरुमुखात् श्रवणं कृत्वा श्रुतस्य किञ्चित् कालं मनसि अनुचिन्तनं कृत्वा तदनन्तरं निदिध्यासनमपि कर्तव्यम्। एवं पौनःपुन्येन त्रयाणां मिलित्वा अभ्यासः कर्तव्यः इति वदन्ति। क्वचित् भाष्येपि तथा दृश्यते। त्रयाणां मिलित्वा अभ्यासः इति क्वचित् दृश्यते, कुत्रचित् बृहदारण्यकभाष्ये वा क्वचित्। भवतु प्रश्नस्य समाधानम् आगतं वा? त्रयाणां मिलित्वा इति इदानीं नाम सर्वे वदन्ति, बहवः वदन्ति, किन्तु अस्माकं पाठ्यक्रमे दृश्यते चेत् श्रवणं समाप्य मननं, मननं समाप्य निदिध्यासनम् इतिवत् दृश्यते। यतोहि श्रवणं नाम तात्पर्यावधारणम्। एकवारं सत्यं। तात्पर्य अवधारिते पुनः तस्य श्रवणस्य अपेक्षा नास्ति इति। किन्तु किन्तु पौनःपुन्येन गुरुमुखात् श्रवणमपि, नाम तात्पर्यावधारणं फलं तस्य। विचारः, श्रवणं नाम किमस्ति? विचाररूपम्। अवगतम्? एवञ्च विचारस्तु पौनःपुन्येन कर्तव्यः। पौनःपुन्येन विचारे क्रियमाणे तात्पर्यावधारणं भवति, फलम् आगच्छति। भवतु भ्रान्तिनिवृत्त्यर्थं पौनःपुन्येन श्रवणं कर्तव्यमिति वदन्ति। नाम इदानीम् उपनिषद् बाहुल्यमस्ति खलु, एकैकाम् उपनिषदम् आदाय तत्र श्रवणं, मननं, निदिध्यासनम् इत्यादिकं कर्तव्यम् इति मिलित्वा कर्तव्यम् इत्यपि वदन्ति। किन्तु निदिध्यासने क्रियमाणे एव ब्रह्मसाक्षात्कारो भवति इत्येव सर्वे वदन्ति। नाम यदा नाम प्रत्ययान्तर अखिलीकृत आत्मप्रत्यय प्रवाहः यदा चलति तदा ब्रह्मसाक्षात्कारः उदेति मध्ये। एवञ्च ब्रह्मसाक्षात्कार अव्यवहितपूर्वत्वं कस्य वर्तते इत्युक्तौ निदिध्यासनस्यैव। पक्ष द्वये, नाम श्रवणं सम्पाद्य मनने प्रवेशः, मननं सम्पाद्य निदिध्यासने प्रवेशः इति वदतां वा, त्रयाणां मिलित्वा पौनःपुन्येन अनुष्ठानम् इति वदतां वा, अयमेव पक्षः अन्ततो गत्वा ब्रह्मसाक्षात्कार अव्यवहितपूर्वत्वं निदिध्यासनस्यैव। भवतां समाधानम् अत्र आगतं वा? नाम श्रवणस्यापि पौनःपुन्येन अभ्यासः अपेक्षते एव, अपेक्षितः। विचारः कर्तव्यः पौनःपुन्येन। बृहदारण्यकस्य तृतीयाध्याये इदम् आगच्छति, तस्मात् ब्राह्मणः पाण्डित्यं निर्विद्य बाल्येन तिष्ठासेत् इत्यत्र तत्र व्याख्या बहु महान् व्याख्या वर्तते, महती व्याख्या। तत्र व्याख्यानावसरे भगवत्पादैः अयं विषयः उक्तः तत्रैव इति इदानीम् ईषत् तथा भाति। तत्र द्रष्टव्यं, नाम त्रयाणां मिलित्वा पौनःपुन्येन अभ्यासः इति तत्र उक्तवन्तः भाष्यकाराः इति ज्ञायते। एकवारं द्रष्टव्यं तत्र। पश्यामि आचार्य। भवतु तस्मात् ब्राह्मणः पाण्डित्यं निर्विद्य इत्यत्र तत् पश्यतु। भवतु न च तस्य ब्रह्मसाक्षात्कारकरणत्वे मानाभावः प्रमाणं किमपि नास्ति। मूलप्रमाणं प्रसङ्ख्यानस्य ब्रह्मसाक्षात्कारकरणत्वे वर्तते वा इत्युक्तौ ततस्तु तं पश्यते निष्कलं ध्यायमानः इति श्रवणात्। निष्कलम् आत्मतत्त्वं ध्यायमानः जीवः ततः तं पश्यते। तेन अनेन किं ज्ञायते? ध्यानस्य प्रसङ्ख्यानरूपस्य तत्साक्षात्कारहेतुत्वं, ब्रह्मसाक्षात्कारहेतुत्वम् अवगम्यते स्पष्टम् इति श्रवणात्। कामातुरस्य व्यवहितकामिनीसाक्षात्कारे प्रसङ्ख्यानस्य करणत्वक्लिप्तेश्च आप्रायणा तत्रापि हि दृष्टम् इत्यधिकरणे विकल्पो विशिष्ट फलत्वात् इत्यधिकरणे च दहरादि अहङ्ग्रहोपासकानां प्रसङ्ख्यानात् उपास्य सगुण ब्रह्म साक्षात्काराङ्गीकाराच्च किमस्ति? ततस्तु पश्यते निष्कलं ध्यायमानः इति उक्तं। भवतु इदानीं कश्चन कामातुरः वर्तते, नाम
काञ्चन काञ्चन कन्याम् अतीव इच्छति। इदानीं सा व्यवहिता। इदानीं व्यवहितां तां भावयन् अतीव भावयन् किं भवति, अग्रे सा दृश्यते। सा नास्ति वस्तुतः, किन्तु अत्यन्तं भावयन् अग्रे तां पश्यति। एवञ्च व्यवहितभामिनी साक्षात्कारस्थले कामातुरस्य किं करणं, साक्षात्कारे किं करणं स्यात्? प्रसङ्ख्यानमेव, अभ्यासः, प्रत्ययाभ्यासः एव तत्र साक्षात्कारे करणम् इति क्लुप्तम्। प्रसङ्ख्यानस्य साक्षात्कारकारणत्वं क्लुप्तम्। एवञ्च प्रकृतेऽपि ब्रह्मप्रसङ्ख्यानस्य ब्रह्मविषयकसाक्षात्कारकरणत्वमपि उच्यताम्। किञ्च लौकिकन्याय एव न, लौकिकदृष्टान्त एव नास्ति, अपि तु आप्रायणात् तत्रापि दृष्टम् इत्यधिकरणे तत्र इदमेव चिन्तितं, यं यं वापि स्मरन् भावं त्यजत्यन्ते कलेवरं तं तमेव इति कौन्तेय सदा तद्भावभावितः इत्यत्र निरन्तरम् आप्रायणं नाम मरणपर्यन्तम् उपासनायां क्रियमाणायाम् उपास्यस्य साक्षात्कारो भवति। तदनन्तरम् उपास्य भावापत्तिः, उपास्य भावं प्राप्नोति, उपास्ये एकीभूतो भवति इत्यादिकं तत्र प्रतिपादितं। किञ्च विकल्पोविशिष्टफलत्वादित्यत्रापि अधिकरणे दहरविद्यायाम् अहङ्ग्रहोपासनस्य तत्र किमुक्तं, सगुणब्रह्मसाक्षात्कार फलकत्वम् उपासनस्य उक्तम्। आप्रायणात् तत्र अभिदृष्टम् इत्यत्रापि इत्यत्र उपासना सामान्यस्य उपास्य साक्षात्कार हेतुत्वम् उक्तम् आप्रायणादिति अधिकरणे। विकल्पोविशिष्टफलत्वादित्यत्र तृतीयाध्यायस्य तृतीये पादे गुणोपसंहारपादे तावत् विशिष्य दहरोपासनस्य सगुणब्रह्मसाक्षात्कार हेतुत्वम् उक्तम्। सम्यक्। एवञ्च प्रसङ्ख्यानस्य सगुणब्रह्मसाक्षात्कार हेतुत्वम् अङ्गीकृतं सूत्रभाष्ये, सूत्रे भाष्ये च। अतः तद्वत् प्रकृतेऽपि भवतु ब्रह्मसाक्षात्कार हेतुत्वम्। ननु च प्रसङ्ख्यानस्य प्रमाणेषु अपरिगणनात् तज्जन्यः ब्रह्मसाक्षात्कारः प्रमाणस्यात् न च। आचार्य, कश्चित् प्रश्नः अस्ति। पृच्छतु। महोदय, तत्र प्रसङ्ख्यानेन यथा ब्रह्मणः अनुभूतिः भवति, अत्र यद् उदाहरणं प्रदत्तमस्ति ततः ज्ञायते यत् प्रत्ययाभ्यासेन काचित् कल्पिता मूर्तिः दृश्यते, न तु वास्तविकी मूर्तिः। तद्वत् तर्हि प्रसङ्ख्यानेन श्रवणमनननिधिध्यासनादिना ब्रह्मणः कल्पिता मूर्तिरेव प्रायः स्यात्, वास्तविकी तु न स्यात्। तर्हि प्रसङ्ख्यानस्य कारणत्वं तु अत्र न भवति प्रायः। नाम ईषत् अत्रैव अग्रे आगच्छति, किन्तु तत्र इदं वदामि। नाम कल्पितस्य प्रसङ्ख्यानेन कल्पितस्य यथा प्रत्यक्षं, तथा वस्तुतत्वस्य प्रसङ्ख्यानेन वस्तुतत्वसाक्षात्कारः कुतो न स्यात्। नाम यस्य प्रसङ्ख्यानं तस्य साक्षात्कारः इति कार्यकारणभावस्तु सिद्धः खलु। अवगतम्? एवं महोदय। नाम श्रवणमननादिषु कस्य श्रवणं कस्य मननं क्रियते? आत्मतत्त्वस्य उपनिषदुक्तस्यैव श्रवणं क्रियते, तस्यैव मननं क्रियते, तस्यैव निधिध्यासनं च क्रियते। अतः तत्र कल्पनं किमपि नास्ति। श्रुत्युक्तस्यैव तत्त्वस्य निधिध्यासनेन अथवा श्रुत्युक्तस्यैव निर्गुणतत्त्वस्य उपासनेन तत्साक्षात्कारः शुद्धतत्त्वस्यैव साक्षात्कारो भवति इति। नाम अग्रे आगच्छति। नाम अस्य प्रमाणेषु अपरिगणनादिति अग्रे आगच्छति। भवतां सन्देहस्य अत्र अन्वयः आगच्छति, तदपि श्रूयतां, तदनन्तरं अस्तु। प्रश्नः सम्यक् अस्ति। अत्रापि आगच्छति स एव अंशः। इदानीं किमस्ति, पूर्वम् अस्माभिः चिन्तितमपि खलु, इदानीं प्रमाणजन्यं ज्ञानं प्रमा स्यात्, प्रसङ्ख्यानं प्रमा नास्ति, प्रमाणं नास्ति। प्रसङ्ख्यानं नाम प्रमाणेषु क्वचिदपि प्रसङ्ख्यानं प्रमाणत्वेन न परिगणितम्, अतः तज्जन्यं ज्ञानं प्रमा न भवति इति प्रश्नः अवश्यं। तस्य समाधानं किमुच्यते इति अत्र पश्यामः। अस्तु।
ननु ननु च प्रसङ्ख्यानस्य प्रमाणपरिगणनेषु अपरिगणनात् तज्जन्यः ब्रह्मसाक्षात्कारः प्रमाणः स्यात् न च काकतालीयसंवादी ननु न च काकतालीय संवादी वराटक संख्या विशेष आहार्य ज्ञानवत् अर्थाबाधेन प्रमात्वोपपत्तिः प्रमाण अमूलकस्य प्रमात्वा योगात् आहार्यवृत्तेश्च उपासनावृत्तिवत् ज्ञान भिन्न मानसक्रियारूपतया इच्छादिवत् अबाधितार्थ विषयत्वेपि प्रमात्वा अनभ्युपगमात्। अयं सन्देहः भवतु। अत्र प्रसङ्ख्यानस्य प्रमाणेषु अपरिगणनात् तज्जन्यं ज्ञानं प्रमाण भवति इति खलु प्रश्नः। अस्य प्रश्नस्य पूर्वं समाधानम् उक्तम् एतैः ह्यः अस्माभिः चिन्तितं किमिति काकतालीय अभिसंवादिप्रवृत्तिन्यायेन हस्ते कति वराटकाः सन्ति इत्यत्र तथा आहार्यज्ञानेन उच्यते पञ्चवराटकाः सन्ति इति। तत्र अर्थाबाधात् यथा प्रमात्वं नाम मूलप्रमाणजन्यत्वाभावेपि विषयस्य अबाधात् ज्ञानस्य प्रमात्वं यथा तथा प्रकृतेपि प्रसङ्ख्यानजन्यं ब्रह्मज्ञानं मूलप्रमाणजन्यं न, तथापि विषयस्य ब्रह्मतत्त्वस्य अबाधितत्वात् ज्ञानस्य प्रमात्वं भवतु इति शङ्कायां तत्र उच्यते। तथा नास्ति, प्रमाणजन्यस्य एव प्रमात्वम् इत्येव नियमः। प्रमाण अजन्यं चेत् तस्य विषयाबाधेपि प्रमात्वं न अङ्गीक्रियते। यथा इच्छा वर्तते, इच्छायाः अपि विषयबाधो नास्ति, विषयाबाधमात्रेण इच्छायाः प्रमात्वम् अङ्गीक्रियते वा? नास्ति, नाङ्गीक्रियते। विषयाबाधेपि मनोवृत्तिविशेषः। एवं इदमपि विसंवादि अभिसंवादी भ्रमस्थले नाम यादृच्छिकज्ञानं काकतालीयज्ञानं यत्र वर्तते तत्र नाम पञ्चवराटकाः इति ज्ञानमपि मानसक्रियाविशेषरूपं ध्यानवृत्तिवत्। यथा ध्यानं मानसक्रियाविशेषरूपं न तु ज्ञानप्रवाहः इति समन्वयसूत्रे आचार्यैरे उक्तं खलु। ननु तत्र ध्यानं नाम मानसी क्रिया इत्यारभ्य आचार्यैः प्रतिपादितं। ध्यानं ज्ञानं न भवति, ध्यानं अविद्यमानमपि वस्तु गृह्णाति। नाम ध्यानेन किं कर्तुं शक्यते? अविद्यमानमपि वस्तु आदाय ध्यानं कर्तुं शक्यते। किन्तु ज्ञानं तथा नास्ति, यथाभूतार्थविषयकमेव ज्ञानं भवति। अवगतं? नाम विषयः यथा भवति तथैव ज्ञानमुदेति। ध्यानं तादृशं नास्ति, स्वेच्छया ध्यानं कर्तुं शक्यते। यङ्कञ्चन वस्तु कल्पयित्वा कल्पितमपि तद्वस्तु अस्माभिः ध्यातुं शक्यते। एवञ्च ध्यानं मानसी क्रिया पुरुषतन्त्रत्वात्, ज्ञानं विषयतन्त्रत्वात् मानसी क्रिया न भवति, पृथक् अन्यदेव इत्युक्तम्। एवञ्च प्रकृतेपि किं सञ्जातं? प्रसङ्ख्यानं ध्यानं, प्रसङ्ख्यानं नाम ध्यानमेव खलु, ध्यानविशेषः। एवञ्च ध्यानविशेषस्य प्रसङ्ख्यानस्य विषयबाधा भावेपि यथा प्रमात्वं नास्ति, तद्वत् प्रसङ्ख्यानजन्यस्यापि ब्रह्मज्ञानस्य विषयबाधा भावेपि प्रमात्वं न स्यात् प्रमाणजन्यत्वाभावात्। मानसवृत्तिविशेषः, क्रियाविशेषः मानसी क्रिया एव स्यात् इति अत्र पूर्वपक्षिणाम् आशयः। अवगतः खलु अयम् आशयः? तन् समाधानं किमस्ति इति पश्यामः। प्रमात्वा अनभ्युपगमात् इति चेत् नैवम्। क्लुप्तप्रमाकरण अमूलकत्वेपि ईश्वरमायावृत्तिवत् प्रमात्वोपपत्तेः विषयाबाधतौल्यात्। नाम अत्र इदं स्वीकर्तव्यं। किमिति? इच्छायाः एवं ध्यानस्य च प्रमात्वं कुतो नास्ति इत्युक्तौ ज्ञानत्वाभावात्। अवगतं? प्रमात्वम् इति ज्ञानत्वव्याप्यधर्मः। नाम यत्र ज्ञानत्वं भवति तत्र प्रमात्वं भवितुम् अर्हति।
एवञ्च ध्यानस्य इच्छायाश्च ज्ञानत्वमेव नास्ति इति कृत्वा तत्र प्रमात्वमस्ति वा न वा इति विचारः न कर्तव्यः। किन्तु प्रसङ्ख्यानजन्यं यद् ब्रह्मज्ञानं तद् ज्ञानमेव खलु, ज्ञानमित्येव व्यवह्रियते। एवञ्च अस्य ज्ञानत्वात् विषयाबाधेन प्रमात्वम् अङ्गीकर्तव्यं। यथा ईश्वरीयमायावृत्तिर्वर्तते। ईश्वरीयमायावृत्तिः यद्यपि प्रमाणजन्या नास्ति, प्रमाणेन न जायते ईश्वरीयमायावृत्तिः, प्रमाणजन्यत्वाभावेपि विषयाबाधमात्रेण ईश्वरीयमायावृत्तेः ईश्वरीयज्ञानस्य यथा प्रमात्वम् अङ्गीकृतं तथैव प्रकृतेऽपि अस्तु। यदि ईश्वरीयमायावृत्तेः ईश्वरीयज्ञानस्य प्रमात्वं नाङ्गीक्रियते तर्हि ईश्वरः सर्वज्ञो न स्यात्। मम सर्वविषयिकप्रमा वर्तते ईश्वरस्य इति न स्यात्। एवञ्च विषयाबाधमात्रेण यथा ईश्वरज्ञानस्य मायावृत्तेः इदं कल्पितं नाम प्रमात्वम् अङ्गीकृतं तद्वत् ब्रह्मज्ञानस्यापि मूलप्रमाणजन्यत्वाभावेऽपि तस्य प्रमात्वम् अङ्गीक्रियतां विषयाबाधमात्रेण इत्याशयः। ईश्वरीयमायावृत्तिवत् प्रमात्वोपत्तेः विषयाबाधतौल्यात्। आचार्य, पृच्छतु। ईश्वरीयमायायाः दृष्टान्तः प्रदर्शितः। ईश्वरीयमायावृत्तेः ईश्वरीयज्ञाने तु करणं नास्ति एव, तस्मात् तस्य सिद्ध्यति। अत्र तु करणम् अस्ति, किन्तु तत् प्रमाणेषु वैषम्यमस्ति खलु। नाम अत्र एतेषां कः अभिप्रायः इत्युक्तौ जन्यत्वम् अजन्यत्वम् इत्यत्र नास्ति। नाम एतेषां कः अभिप्रायः, प्रमाणजन्यत्वमेव प्रमात्वप्रयोजकम् इति अङ्गीकृत्य, किमिति प्रमाणजन्यत्वमेव प्रमात्वप्रयोजकम् इत्यङ्गीकृत्य प्रसङ्ख्यानजन्यस्य ब्रह्मज्ञानस्य प्रमात्वं नास्ति इति वक्तव्यं प्रमाण अजन्यत्वात् खलु। अयं प्रयोज्यप्रयोजकभावः ईश्वरीयज्ञाने व्यभिचरितः इति उच्यते। प्रमाणजन्यत्वं प्रमात्वप्रयोजकम् इत्येतादृशः प्रयोज्यप्रयोजकभावः ईश्वरीयज्ञाने व्यभिचरितः। तत्र जन्यत्वमस्ति वा न वा इति कथा अन्या, प्रमात्वमस्ति किन्तु प्रयोजकं नास्ति। तत्र प्रमात्वप्रयोजकं किं तद् नाम प्रमाणजन्यत्वं। तत्र किं कर्तव्यं नाम भवदुक्तरीत्या जन्यप्रमात्वं प्रति नाम जन्यप्रमात्वं प्रति प्रमाणजन्यत्वं प्रयोजकम् इति वक्तव्यं। नाम जन्यत्वे सति प्रमात्वं यत्र वर्तते तत्र इति। तथापि ईश्वरीयज्ञाने व्यभिचारो भवति। यतः नैयायिकानामिव ईश्वरीयं ज्ञानं सिद्धान्ते नाम मायावृत्तिविशेषः ईश्वरज्ञानम् इत्यङ्गीकारे तस्य अजन्यत्वं वक्तुं न शक्यते। यतः प्रलयकाले मायावृत्तिः न भवति। तदनन्तरं तत्र अस्ति खलु परिभाषायां सर्गाद्यकाले सृज्यमान प्राणिकर्म सहकृत तथा किमपि प्राणिकर्म सहकृत माया इदमिदानीं स्रष्टव्यम् इत्याद्याकारेण परिणमते इति। इदानीं वाक्यं न स्मृतौ नास्ति। किमस्ति, सृज्यमान प्राणिकर्म वशात् मायायां वृत्तिविशेषाः जायन्ते। एवञ्च ईश्वरीयज्ञानं मायावृत्तिरूपमपि ज्ञानं जन्यमेव। अतः अस्माकं ईश्वरीज्ञानस्य जन्यत्वेपि इदानीं जन्यत्वं नाम मायाजन्यत्वमेव वक्तव्यं। मायायाः प्रमाणेषु परिगणनं नास्ति, अतः क्लेशः तत्रापि भवत्येव। अवगतं खलु। भवतु। एवञ्च अतएव मायावृत्तिवत् इत्युक्तं, स्वरूपज्ञानमादाय नोक्तम्। अत्र केचन वदन्ति स्वरूपज्ञानमादाय सर्वज्ञत्वं वदन्ति, तत्पक्षे नास्ति। मायावृत्तिमादाय सर्वज्ञत्वं ये वदन्ति तत्पक्षमवलम्ब्य अत्र प्रतिपादयन्ति। अतएव ईश्वरमायावृत्तिवत् प्रमात्वोपत्तेः विषयाबाधतौल्यात्। भवतु। अत्र इदानीं समीचीनः प्रश्नः सम्यक् आगच्छति। इदानीं मार्गद्वयेपि प्रसङ्ख्यानस्य
विचारितादविचारिताद्वा वेदान्तात् ब्रह्मावगतिमूलकतया प्रसङ्ख्यानजन्यस्य ब्रह्मसाक्षात्कारस्य प्रमाणमूलकत्वाच्च। किमस्ति? प्रमाणजन्यत्वं नास्ति चेदपि प्रमाणप्रयुक्तत्वं वर्तते। प्रमाणमूलकत्वं तदेव प्रमाणप्रयुक्तत्वम्। अत एव अत्र आदौ किमुक्तं? वेदाध्ययनानन्तरम् अध्ययनेन आपातप्रतिपन्ने ब्रह्मणि जिज्ञासवतः एव पुरुषस्य श्रवणादिषु सामर्थ्याभावे उपासनायां प्रवेशः इति। एवञ्च अन्ततो गत्वा किमागतम्? निर्गुणोपासना पक्षे वा नाम योगमार्गे, योगमार्गो नाम श्रवणादिरहित निर्गुणोपासना मात्रम्। अस्मिन्नपि पक्षे निर्गुणोपासना कथं प्राप्ता? वेदान्तवशादेव खलु। वेदान्तविषयस्यैव नाम वेदान्ततत्त्वस्यैव उपासना क्रियते इति कृत्वा वेदान्तमूलकत्वं वर्तते। तत्रापि श्रवणमनननिधिध्यासन प्रणाढ्यां तत्र विचारितवेदान्तस्यैव तत्र प्रवेशो वर्तते। एवञ्च विचारिताद्वा अविचारिताद्वा वेदान्तादेव परम्परया ब्रह्मज्ञानम् उत्पद्यते इति कृत्वा उभयत्रापि वेदान्तमूलकत्वं वर्तते। अतः न दोषः, वेदान्तमूलकत्वात् प्रमाणमूलकत्वात् न दोषः इति वदन्ति। उक्तञ्च कल्पतरुकारैः वेदान्तवाक्यज किमस्ति? वेदान्तवाक्यज ज्ञानभावनाजा परोक्षधीः मूलप्रमाणदार्ढ्येन न भ्रमत्वं प्रपद्यते इति। किमस्ति? वेदान्तवाक्यजं यद् ज्ञानं नाम आपातज्ञानं वा भवतु अथवा वेदान्तात् जातं परोक्षसत्तानिश्चयरूपं वा ज्ञानं भवतु नाम श्रवणादिप्रणाढ्यं श्रवणमनननिधिध्यासन स्थले श्रवणेन तात्पर्यनिश्चयो भवति खलु, नाम परोक्षसत्तानिश्चयः भवति। एवञ्च परोक्षसत्तानिश्चयरूपं यज्ञानं वेदान्तवाक्यजन्यं तस्य भावना नाम तद्विषयस्य भावना अत्र क्रियते निधिध्यासने। योगमार्गे चेत् आपाततः ज्ञानं जातं, वेदान्तेन आपातज्ञानं किञ्चित् जातं ब्रह्मविषयकं। तद्विषयस्य ब्रह्मतत्त्वस्य गुरुमुखात् निर्गुणमिति ज्ञातस्य उपासना क्रियते, निर्गुणोपासना। अत्रापि वेदान्तवाक्यज ज्ञानभावना एव वर्तते इति कृत्वा मूलप्रमाणदार्ढ्येन मूलप्रमाणस्य दृढस्य विद्यमानत्वात् अस्य भ्रमत्वं नागच्छति, प्रमात्वम् आगच्छत्येव इत्यभिप्रायः। न च प्रामाण्यपरतस्त्वापातः अपवादनिरासाय मूलशुद्ध्यनुरोधात्। अत्र इदानीं क्लेशः आगतः पुनः। वेदान्तिनः स्वतः प्रामाण्यवादिनः खलु। स्वतः प्रामाण्यं नाम किं तत् ज्ञानसामान्य ज्ञानसाधारणकारणजन्यत्वं तथा तादृशं किञ्चित् वर्तते। नाम यदेव ज्ञानकारणं तदेव ज्ञानगतप्रमात्वस्यापि कारणं भवति चेत् प्रामाण्यस्य स्वतस्त्वम्। इदानीं किमुक्तं? ज्ञानस्य कारणं किम् इत्युक्तौ प्रसङ्ख्यानं ज्ञानस्य करणं, ब्रह्मज्ञानस्य करणं प्रसङ्ख्यानं। किन्तु ब्रह्मज्ञाने प्रमात्वस्य प्रयोजकं किमुक्तं? प्रसङ्ख्यानातिरिक्तं श्रवणं वा यत्किञ्चित् वेदान्तवाक्यम्। एवञ्च ज्ञानसाधारणकारणातिरिक्तकारणजन्यत्वं वर्तते इति कृत्वा परतस्त्वापत्तिः इति चेत् तथा नास्ति। अत्र ब्रह्मज्ञाने प्रमात्वोत्पत्तौ वेदान्तवाक्यस्य कारणत्वं नोच्यते, किन्तु प्रमात्वसन्देहे प्रमात्वम् उत्पद्यते। क्वचित् प्रामाण्यसन्देहे प्रमाणान्तरेषु अन्वेषणं भवति खलु, तावन्मात्रेण प्रामाण्यपरतस्त्वं नागच्छति। एवञ्च ब्रह्मज्ञानं प्रमाण वा इति सन्देहे मूलप्रमाणशोधनात् नाम मूल श्रूयते अतः आचार्य। प्रामाण्यप्रतिस्थापत्तिर् नास्ति। वदतु भो। मध्ये तत्
स्थगितं जातमासीत् न श्रुतं किमपि। ओ कट् जातं वा? भवतु, वदामि। किमपि नास्ति। इदानीं प्रामाण्यपर प्रामाण्यपरतस्त्वम् आशङ्कितं। प्रामाण्यपरतस्त्वं नाम ज्ञानसाधनातिरिक्तसाधनजन्यत्वम्। इदानीमत्र ब्रह्मज्ञानसाधनं किमस्ति? प्रसङ्ख्यानं। प्रसङ्ख्यानातिरिक्तं साधनं वेदान्तवाक्यं। वेदान्तवाक्यात् ब्रह्मज्ञाने प्रमात्वोत्पत्तौ अवगतं। ब्रह्मज्ञानं प्रसङ्ख्यानेन उत्पद्यते, किन्तु ब्रह्मज्ञानगतं प्रमात्वम् अन्येन वेदान्तवाक्येन उत्पद्यते इति कृत्वा अत्र प्रामाण्यपरतस्त्वम् आशङ्कितं। तत्र समाधानमुच्यते, तथा अस्माभिः नाम प्रमात्वं, ब्रह्मज्ञाने प्रमात्वं कारणान्तरेण उत्पद्यते इति अस्माभिर्नोच्यते। तर्हि किमुच्यते? ब्रह्मज्ञानं प्रमा न वा, प्रमा भवति वा न वा इति कस्यचित् सन्देहे सति मम प्रसङ्ख्यानेन जातमिदम्, इदं ज्ञानं प्रमा भवति वा न वा इति सन्देहे सति मूलप्रमाणस्य वेदान्तवाक्यस्य अनुसन्धानं कर्तव्यं। नाम वेदान्तवाक्यादेव इदं जातं ज्ञानम्, अतः अत्र प्रमात्वम् अस्ति एव इति निर्णयः कर्तव्यः इति मूलप्रमाणशोधनं कर्तव्यम् इत्येव अस्माभिरुक्तं। न तु ब्रह्मज्ञानजनकं यत् प्रसङ्ख्यानं तदतिरिक्तेन वेदान्तवाक्येन प्रमात्वम् उत्पद्यते इति परतस्त्वानुकूल्येन अस्माभिर्नोक्तम्। अतः प्रामाण्यस्य परतस्त्वं नास्ति, स्वतस्त्वमेव इति तत्र प्रसङ्गागतमपि विचारं वदन्ति। अवगतो वा विषयः? अवगतम्। अग्रे गच्छामि। तर्हि एतावत्पर्यन्तं ब्रह्मसाक्षात्कारे किं करणं? प्रसङ्ख्यानम् इत्युक्तं। भवतु। अन्यः पक्षः, भामतीकाराणां पक्षः। इदानीं ब्रह्मसाक्षात्कारे मन एव करणम् इति। अन्ये तु एषोऽणुरात्मा चेतसा वेदितव्यः, दृश्यते त्वग्रीया बुद्ध्या इत्यादि श्रुतेः मन एव ब्रह्मसाक्षात्कारे करणम्, मन एव ब्रह्मसाक्षात्कारे करणम् इति अन्ये वदन्ति। भामतीमतानुयायिनः। तेषां किमस्ति तत्र मूलं किमस्ति इत्युक्तौ एषोऽणुरात्मा चेतसा वेदितव्यः। अयम् अणुः सूक्ष्मः आत्मा चेतसा वेदितव्यः। चेतसा नाम मनसा इत्यर्थः। चित्तं मन एव खलु। दृश्यते त्वग्रीया बुद्ध्या, अग्रीयया इत्युक्तौ शार्प् नाम सूक्ष्मवस्तु ग्रहणयोग्यया बुद्ध्या दृश्यते, आत्मतत्त्वं दृश्यते इत्यादि श्रुतेः मन एव ब्रह्मसाक्षात्कारे करणम् इति ज्ञायते। किञ्च तस्य सोपाधिक आत्मनि अहंवृत्तिरूपप्रमाकरणत्वक्लिप्तेः किञ्च सोपाधिके आत्मनि, नाम सोपाधिकः आत्मा जीवात्मा, जीवात्मनि अहम् इति वृत्तिं जनयिष्यति खलु। अहम् इति अस्माकं ज्ञानं भवति वा न वा? भवति खलु। अहमिति सोपाधिकात्मविषयकं यत् ज्ञानं तस्य करणं किं स्यात् इत्युक्तौ मन एव, अन्यत् किमपि नास्ति। एवञ्च सोपाधिकात्मनि अहमिति ज्ञाने मनसः कारणत्वं क्लुप्तं, करणत्वं क्लुप्तम्, अतः प्रकृते अपि तद्भवतु। किञ्च बृहदारण्यके एकं वर्तते, नाम स्वप्नप्रपञ्च विपरीत इदं स्वप्नप्रपञ्च विपरीत प्रमात्रादिज्ञानसाधनस्य अन्तःकरणस्य इत्यादि पञ्चपादिक विवरणग्रन्थैरपि तथा प्रतिपादनात्। पञ्चपादिकाग्रन्थे नाम वस्तुतः तैः अर्थान्तरे इदम् उक्तं, किन्तु एतदानुकूल्येनैव आदाय स्वप्नप्रपञ्च विपरीत प्रमात्रादि ज्ञानसाधनस्य अन्तःकरणस्य, नाम सर्वस्यापि साधनं किमस्ति? अन्तःकरणमेव इति पञ्चपादिका तद्विवरणेऽपि उक्तम्। भवतु, इदं सर्वं भवतु। अहमेवेदं सर्वोऽस्मीति मन्यते सोऽस्य परमो लोकः इति कश्चन विषयः बृहदारण्यके वर्तते। किमस्ति? बृहदारण्यके एवम् उक्तं, कस्यचित् पुरुषस्य स्वप्ने ब्रह्मसाक्षात्कारो जातः। सः स्वप्ने एवं चिन्तयति, किं
अहमेवेदं सर्वं सर्वोऽस्मीति सर्वोऽपि अहमेव अस्मि इति मन्यते सोऽस्य परमो लोकः इति स्वाप्निकब्रह्मसाक्षात्कारम् अनुवदति बृहदारण्यकश्रुतिः। इदानीं स्वाप्निकब्रह्मसाक्षात्कारे किं करणं स्यात् इत्युक्तौ मन एव इति वक्तव्यम्, अन्यत् किमपि नास्ति। स्वप्ने करणं किं स्यात्, मन एव। स्वाप्नब्रह्मसाक्षात्कारकरणत्वं मनसः एव अगत्या वक्तव्यम्। एवं च जागरणकाले ब्रह्मज्ञानस्यापि मनसः एव करणत्वं भवतु, अन्यस्य कुतः? तदा करणान्तराभावात्, स्वप्नकाले करणान्तराभावात् मनसः एव वक्तव्यं, जागृतेऽपि तस्यैव भवतु। प्रसङ्ख्यानं तु मनस्सहकारिभावेन उपयुज्यते। पूर्वं प्रसङ्ख्यानम् उक्तं खलु, तत् मनस्सहकारितया उपयुज्यते। वाक्यार्थभावना परिपाकसहितम् अन्तःकरणं त्वम्पदार्थस्य अपरोक्षस्य तत्तदुपाध्याकार निषेधेन तत्पदार्थताम् आविर्भावयति इति भामती वचनात्। भामत्याम् इदं स्पष्टमुक्तं। किमुक्तम् इत्युक्तौ तत्तदुपाधिविशिष्टस्य जीवस्य तत्तदुपाध्याकार निराकरणपूर्वकं ब्रह्मात्मतां दर्शयिष्यति मनः। इति भामती वचनात्। ज्ञानप्रसादेन विशुद्धसत्त्वस्ततस्तुतं पश्यते निष्कलं ध्यायमानः इति श्रुतावपि ज्ञानप्रसादशब्दित चित्तैकाग्र्ये हेतुतयैव ध्यानोपादानात्। प्रसङ्ख्यानं तु मनस्सहकारितया उपयुज्यते इत्युक्तं। तत्र नाम भामनी कामातुरस्य भामनी साक्षात्कारस्थले भवतु, अन्यत्र कुत्रापि वा भवतु, प्रसङ्ख्यानसहकृतं मन एव साक्षात्कारे करणं। प्रसङ्ख्यानमेव साक्षात्करणं न भवितुमर्हति। श्रुतावपि ध्यायमानः ततस्तुतं पश्यते निष्कलं ध्यायमानः इत्युक्तं खलु। ततः पूर्वमस्ति ज्ञानप्रसादेन विशुद्धसत्त्वः ततस्तुतं पश्यते निष्कलं ध्यायमानः इति वर्तते। इदानीम् अत्र पश्यतु, ज्ञानप्रसादेन विशुद्धसत्त्वः इत्यत्र अन्वयः सम्यक् नास्ति। अतः एवम् अन्वयः कर्तव्यः, विशुद्धसत्त्वः सन् ध्यायमानः तदनन्तरं ज्ञानप्रसादेन तं पश्यते इति। अवगतम्? अनेन किं ज्ञायते? ज्ञानप्रसादेन इत्युक्तौ चित्तैकाग्र्यद्वारा, नाम एकाग्रचित्तेन। ज्ञानप्रसादो नाम चित्तैकाग्र्यम्। एवञ्च ज्ञानप्रसादेन इत्यस्य एवं वक्तव्यम्, एकाग्रचित्तेन तं पश्यति। तत्र ध्यानम् आनुकूल्यं सम्पादयति केवलं। विशुद्धसत्त्वस्सन् निष्कलं ध्यायमानः सः साधकः ज्ञानप्रसादेन एकाग्रचित्तेन तं पश्यति इत्यन्वयः कर्तव्यः। एवञ्च निदिध्यासनसहकृतस्य मनसः एव करणत्वम् इति। श्रुतावपि ज्ञानप्रसादशब्दित चित्रैकाग्र्य हेतुतयैव ध्यानोपादानात्, न तु प्रसङ्ख्यानं स्वयं करणं। तस्य क्वचिदपि ज्ञानकरणत्व अक्लुप्तेः कामातुरकामिनी साक्षात्कारादावपि प्रसङ्ख्यानसहकृतस्य मनसः एव करणत्वोपपत्य अक्लुप्त ज्ञानकरणान्तरकल्पना योगात् इति अयं पक्षः। एतावत्पर्यन्तम् अवगतं खलु? अग्रे गच्छामि। इदानीम् अत्र करणत्वविचारे, ब्रह्मसाक्षात्कारकरणविचारे अन्तिमः पक्षः इति वेदान्तवाक्यमेव करणम् इति पक्षः। अपरे तु तद्धास्य विजिज्ञौ तमसः पारं दर्शयति आचार्यवान् पुरुषो वेद तस्य तावदेव चिरम् इति सर्वत्रापि ततहास्य विजिज्ञौ इत्यत्र अस्य पितुः उपदेशात्, अस्य इत्यस्य
अस्य पितुः उपदेशात् विजज्ञौ ज्ञातवान् नाम उपदेशात् ज्ञातवान् इति तमसः पारं दर्शयति भगवान् सनत्कुमारः तमसः पारं दर्शयति केन दर्शयति वाक्यात् दर्शयति सम्यक् एवञ्च आचार्यवान् पुरुषः वेद विजानाति आचार्यवान् एव पुरुषः विजानाति इति दृष्टान्तपूर्वकं तत्र उक्तवान् यथा नाम तत्र अयं दृष्टान्तः आगतः केचन चोराः आगत्य कञ्चन पुरुषं नाम सर्वं राबरी कृत्वा चौर्यं कृत्वा तस्य हस्तादिकं बद्ध्वा त्यक्त्वा गच्छन्ति कश्चन आगत्य बन्धात् विमोचनं दत्वा एवं गच्छ इति सूचयति तस्य सूचनामनुसृत्य अयं गच्छति इदानीं कश्चन आगत्य बन्धविमोचनं यदि न करिष्यति तर्हि अयं बद्धः सन् कथं स्वयं गन्तुं प्रभवति अन्यत्र तत्रैव मृतो भविष्यति खलु एवञ्च आचार्यस्य अपेक्षा तत्र वर्तते इति दृष्टान्तमुखेन उक्त्वा आचार्यवान् पुरुषो वेद इत्युक्त्वा उपदेशस्य अपेक्षां दर्शयिष्यति श्रुतिरेव अनेन ज्ञायते ब्रह्मसाक्षात्कारे उपदेशः नाम वेदान्तवाक्यमेव करणम् इति ज्ञायते इत्यादि श्रुतिषु आचार्योपदेशानन्तरमेव ब्रह्मसाक्षात्कारोदये जीवन्मुक्तिश्रवणात् वेदान्तविज्ञानसुनिश्चितार्थाः इति ज्ञानान्तर नैरपेक्षश्रवणात् तन्त्वोपनिषदं पुरुषम् इति ब्रह्मणः उपनिषदेकगम्यत्वश्रवणाच्च औपनिषदं महावाक्यमेव ब्रह्मसाक्षात्कारे करणं न मनः यन्मनसा न मनुते इति तस्य ब्रह्मसाक्षात्कारकरणत्वनिषेधात् भवतु तावत्पर्यन्तम् अनन्तरं पश्यामः वेदान्तविज्ञानसुनिश्चितार्थाः इत्यत्र वेदान्तविज्ञानं नाम वेदान्तजन्य ज्ञानेन सुनिश्चितार्थाः एते सन्यासिनः इति सन्यासिनां नमस्कारादिकम् अस्माभिः क्रियते खलु एवञ्च तत्र किमुच्यते वेदान्तजन्य ज्ञानेन निश्चितः अर्थः तेषां लब्धः नाम वाक्यादेव तेषां ब्रह्मसाक्षात्कारः जातः इत्यवगम्यते तादृशज्ञानानन्तरं नैरपेक्ष्यञ्च उच्यते अन्यत् किमपि नास्ति नाम सर्वं लब्धप्रायमेव तेषां लब्धप्रायं न सर्वं लब्धमेव तेषाम् इति एवञ्च वाक्यजन्यज्ञानानन्तरं कृतकृत्यता तत्र अवगम्यते एवञ्च वाक्यजन्यं ज्ञानं ब्रह्मज्ञानमेव ब्रह्मज्ञानस्य करणं वेदान्तवाक्यमेव इति सुस्पष्टं तत्र अवगम्यते किञ्च तन्त्वौपनिषदं पुरुषं पृच्छामि इति पुरुषस्य औपनिषदमिति विशेषणं वर्तते औपनिषदत्वं नाम किम् उपनिषदैकसमधिगम्यत्वम् इदानीं यदि मनसा ज्ञातः भवति तर्हि उपनिषदैकसमधिगम्यत्वं परमात्मनः कथम् उपपद्यते नोपपद्यते खलु अतः तत्र मनः साक्षात्करणं न नाम वृत्तिं जनयिषि वृत्त्युपादानद्वारा नाम ब्रह्माकार अखण्डाकार वृत्तिर्वर्तते खलु तादृशवृत्तेः उपादानभूतं मनः तावदेव न करणं ब्रह्मसाक्षात्कारे मनः करणं न वेदान्तवाक्यमेव करणं मनः केवलं तत्र उपादानमात्रम् इति ज्ञातव्यम् आचार्य पृच्छतु यः करणविचारः जातः जायमानः अत्र तु करणविचारः जायमानः तत्र करणस्य लक्षणं किम् करणत्वं नाम किम् करणत्वं नाम असाधारणकारणं करणम् इत्येव नैयायिकैः यदुच्यते असाधारणं कारणं व्यापारवत्वं मास्तु असाधारणं यत् कारणं तत् करणम् इति भवतु तत्र मध्ये अवान्तरव्यापारः कः इत्यादिकं भवतु व्यापारवत्वमपि वक्तुं शक्यते किन्तु व्यापारवदसाधारणकारणम् इत्युक्तौ प्रसङ्ख्यानस्य न स्यात् मनसः एवं वेदान्तवाक्यस्य च व्यापारवत्वं वक्तुं शक्यते
किन्तु प्रसङ्ख्यानस्य करणत्वं वक्तव्यं चेत् मध्ये व्यापारः कोऽपि नास्ति तत्र प्रसङ्ख्यानानां तु साक्ष्यं फलायोगव्यवच्छिन्नं करणं स्यात्। तत्र स्यात् तथा वक्तव्यं किन्तु किन्तु व्यापारवत्वं वक्तुं न शक्यते भवतु व्यापारवत् असाधारणं कारणं करणं अथवा नैयायिकैः यादृशं करणत्वम् उच्यते तादृशमेव करणत्वम् इदानीम् अत्र मनः उपादानत्वेन प्रविष्टं न तु करणत्वेन इति अत्र वदन्ति नाम उपादानमिति मया अत्र केवलं अत्र नोक्तम् इदानीं सद्यः प्रसङ्गेन आगतम् अहं केवलं स्पष्टार्थं वदामि एवञ्च किमस्ति औपनिषदत्वादि विशेषणम् इत्यादिकं तदा एव उपपद्यते यदा वाक्यस्य करणत्वम् एवञ्च औपनिषदं महावाक्यमेव ब्रह्मसाक्षात्कारे करणं न मनः यन्मनसा न मनुते इति तस्य ब्रह्मसाक्षात्कारकरणत्वनिषेधात् अवगतं ब्रह्मणः ब्रह्मसाक्षात्कारकरणत्वं यन्मनसा न मनुते येनाहुर्मनोमतं तदेव ब्रह्मत्वं विद्यनेदमुपासते इत्यनेन करणत्वनिषेधात् मनः करणमिति न वक्तव्यम् न च अपक्वमनोविषयमिदं येनाहुर्मनोमतम् इति वाक्यशेषेण मनोमात्रग्रहणात् किमिति यन्मनसा न मनुते केचन एवं वदन्ति यन्मनसा न मनुते इति अपक्वस्य मनसः अविषयत्वं वदति केवलं श्रुतिः संस्कृतस्य तु मनः आत्मतत्त्वं विषयः भवितुमर्हति इति तु न वक्तव्यं येनाहुर्मनोमतम् इति मनोमात्रस्य वाक्यशेषे ग्रहणात् अत्रापि मनोमात्रस्यैव करणत्वनिषेधः इत्येव वक्तव्यं न चैवं यद्वाचानभ्युदितम् इति शब्दस्य तत्करणत्वं निषिध्यते इति शङ्क्यं मनःकरणत्ववादिनामपि शब्दस्य निर्विशेषे परोक्षज्ञानकरणत्वस्य अभ्युपगतत्वेन तस्य यतो वाचो निवर्तन्ते अप्राप्य मनसा सह इति श्रुत्यनुरोधेन शब्दार्थप्राप्तिरूप शक्तिमुखेन शब्दस्य तत्करणत्वनिषेधे तात्पर्यस्य वक्तव्यतया शक्यसम्बन्धरूपलक्षणामुखेन तस्य तत्करणत्व अविरोधात् भवतु यथा यन्मनसा न मनुते इति मनसः करणत्वनिषेधः श्रूयते तद्वत् यद्वाचानभ्युदितम् इति वागीन्द्रियस्य वाक्यानाञ्च तत्र करणत्वनिषेधः ब्रह्मज्ञानकरणत्वनिषेधः श्रूयते इति चेत् तत्र सिद्धान्ती एवं वदति इदानीं ब्रह्मसाक्षात्कारे मन एव करणम् इति ये वदन्ति तेषामपि पक्षे वाक्यस्य नैरपेक्षं वक्तुं न शक्यते नाम वाक्यम् अनपेक्ष्य मन एव साक्षात् ब्रह्मसाक्षात्कारं जनयिष्यति इति वक्तुं न शक्यते किमुच्यते तैः मनःकरणत्ववादिभिः इत्युक्तौ वेदान्तवाक्येन निर्विशेषे ब्रह्मणि प्रथमतः परोक्षज्ञानं जायते परोक्षज्ञानानन्तरं तस्य मननं कृत्वा नाम परोक्षज्ञानविषयस्य परोक्षसत्तानिश्चयानन्तरं तस्य आत्मतत्त्वस्य मननं कृत्वा तदनन्तरं निदिध्यासनं क्रियते चेत् मनोरूपादिन्द्रियात् ब्रह्मसाक्षात्कारो भवति इति ते वदन्ति अत्र पश्यन्तु निर्विशेषे ब्रह्मणि परोक्षज्ञानकरणत्वं तु वाक्यस्य वक्तव्यं तर्हि तत्र यतो वाचो निवर्तन्ते अप्राप्य मनसा सह इत्यादीनां वाक्यानां कथं तत्र समन्वयः कर्तव्यः तस्मिन् पक्षे नाम परोक्षज्ञानसिद्ध्यर्थं वा कश्चन अन्वयः कर्तव्यः खलु कथं कर्तव्यः इत्युक्तौ अहं वदामि कथं कर्तव्यम् इति सिद्धान्ती वदति वाक्यं शक्तिमुखेन ब्रह्मतत्त्वं न बोधयति अपि तु लक्षणामुखेनैव ब्रह्मतत्त्वं बोधयति एवञ्च वाक्यस्य मुख्यावृत्तिर्या वर्तते शक्तिः इति एवञ्च शक्तिरूपया वृत्त्या
नाम ब्रह्म ग्रहीतुं न शक्यते इत्येव यतो वाचो निवर्तन्ते अप्राप्य मनसा सह इति वाक्यस्य तात्पर्यं। यद्वाचानभ्युदितम् इत्यस्यापि तदेव तात्पर्यं। नाम वाक्यस्य ब्रह्म शक्यं न भवति इत्येव तत्र अभिप्रायः। लक्षणामुखेन तु वाक्यं ब्रह्मतत्त्वं बोधयत्येव, तत्र श्रुतिविरोधः कोऽपि नास्ति। अतएव श्रोतव्यः इत्यादिना तस्य वाक्यजन्यवृत्तिविषयत्वम् उक्तम्। सम्यक् अवगतः खलु? एवञ्च मनःकरणत्ववादिभिरपि अयं विषयः अङ्गीकर्तव्यः इति कृत्वा अस्माभिः तदेव अङ्गीक्रियते, तस्यैव करणत्वम् अङ्गीक्रियते। ब्रह्मसाक्षात्कारेपि वाक्यमेव करणम्। न च मनसैवानुद्रष्टव्यम् इति श्रुतिसिद्धं मनसोऽपि तत्करणत्वं न पराकर्तुं शक्यम् इति वाच्यं। शब्दसाक्षात्कारजनने तदैकाग्र्यस्य अपेक्षितत्वेन हेतुत्वमात्रेण तृतीयोपपत्तेः। मनसा ह्येव पश्यति मनसा शृणोति इत्यादौ तथा दर्शनात्। गीताविवरणे भाष्यकारीय मनःकरणत्ववचनस्य मतान्तराभिप्रायेण प्रवृत्तेः इत्याहुः। इदानीं किमस्ति? मनसैव अनुद्रष्टव्यम् इति श्रूयते खलु। मनसैव अनुद्रष्टव्यम् इति श्रूयते, तर्हि मनसः करणत्वं कथं निराक्रियते इत्युक्तौ तत्र मनसः करणत्वं नोच्यते, हेतुत्वमात्रम् उच्यते। अतः मनसः एकाग्रता अत्यन्तम् अपेक्षते। वाक्येनैव यद्यपि ब्रह्मज्ञानम् उत्पद्यते तथापि तत्र एकाग्रता अपेक्षते सूक्ष्मवस्तुग्रहणवेलायाम्। अतः तत्र हेतुत्वम् अभिप्रेत्य श्रुत्या मनसैवानुद्रष्टव्यम् इति तृतीया प्रयुक्ता। किञ्च अस्माभिः चिन्तितं खलु तत्र उपादानत्वेन रूपेण तस्य कारणत्वम् अस्ति इति कृत्वापि तत्र हेत्वर्थे तृतीया सम्भवति। किञ्च अत्र लोकेपि एवमस्ति, बृहदारण्यकेपि मनसा पश्यति मनसा शृणोति इति। मनसा पश्यति, कथं पश्यति? चक्षुषा खलु पश्यति, श्रोत्रेण खलु शृणोति इत्युक्तौ सर्वेन्द्रियद्वारा मनः एव तत्तदाकार रूपेण परिणमते खलु। किञ्च मनः परिणामः एव ज्ञानम् इति वक्तव्यम्। एवञ्च मनसा शृणोति मनसा पश्यति इत्यत्र हेतुत्वमात्रेण, नाम करणत्वं नास्ति चेदपि, नाम प्रत्यक्षे चक्षुरिन्द्रियस्यैव करणत्वं न मनसः, तथापि मनसा पश्यति इति प्रयोगः यथा तद्वदेव मनसैवानुद्रष्टव्यम् इत्यत्रापि ब्रह्मसाक्षात्कारे करणत्वाभावेपि तृतीया प्रयोगः उपपद्यते। गीता भवतु अत्र शास्त्राचार्योपदेश शमदमादिसंस्कृतं मनः आत्मदर्शने करणम् इति भगवद्गीता भाष्ये श्रूयते। किञ्च इदानीं भाष्यकारविरोधः आगतः। भाष्यकारैः किमुक्तम्? तत्र किमपि अस्ति, आगमाचार्योपदेश शमदमादिसंस्कृतं मनः आत्मदर्शने करणम् इति वाक्यम्। आगमाचार्योपदेश शमदमादिसंस्कृतं मनः करणम् इति मनसः करणत्वम् उक्तं खलु आचार्यैः। इत्युक्तौ तत्र पक्षान्तरम् अभिप्रेत्य अभ्युपगम्यवादः, तत्र सिद्धान्तः नोक्तः आचार्यैः, भवतु नाम इति अभ्युपगम्य मनसः करणत्वम् उच्यते इति द्रष्टव्यम्। एवञ्च ब्रह्मसाक्षात्कारे किं करणं? वाक्यमेव करणम् इति अत्र सिद्धान्तितम्। भवतु। इदम् अन्तिमं मतं केषाम् आचार्याणां? विवरणाचार्याणां, विवरणप्रभृति एतेषां विवरणाचार्याणाम् अयं पक्षः। मनःकरणत्ववादपक्षः भामतीकाराणाम् इति। प्रसङ्ख्यानं करणम् इति केषामिति न ज्ञायते, तत्र विद्यारण्यप्रभृतीनामेव स्यात्। यतः तत्र द्वितीयः पक्षः तैरेव आनीतः खलु योगमार्गः इति। अतः विद्यारण्यप्रभृतीनां तथा
अभिप्रायः स्यात् कदाचित्। भवतु अत्र तदनन्तरं शाब्दापरोक्षवादः अत्र आरभ्यते। मम किञ्चित् कार्यमस्ति अद्य, क्वचित् विलम्बः जातः, अतः श्वः पश्यामः। श्वः प्रातः उपनिषत् पाठः, मध्याह्ने इदम् अत्र स्थापयामः। भवतु वा? अस्तु आचार्य। भवतु, श्वः मिलामः पुनः। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्यास्वरूपां तां शारदां प्रणमाम्यहम्। शारदां